उन नमो बुद्धाय न जातो न मृतस्य वा अनारूपिणे वरूपवान् संसारो न निर्वाणो न काराय न मर्तुते हे मर्तंस करो नित्ये हे मर्चे सौखे गतं पारं अम्बुद्धराजा ननु नोति एम्बुद्धनिक्ले ससंकोका अम्बुकराये नमस्तुते हे धारितांबो तिसत्वेश्च अधर्माधर्मात्मकं शुभम् अधर्मानां परमं धर्मम् अन्धकाराय नमोऽस्तुते हे येतास्तितं तथा न स्यात् अयेता न स्यात् तथापि न अयेता बादि तथाकारि हे काराय नमोऽस्तुते हे पञ्चाक्षरमिदास्तोतं अपवित्रं पापनाशनं असकृतं च दयायुक्तं सर्वपापक्षयो भवेत् इति बुद्धपदार्थस्य पञ्चाक्षरमिदास्तोतं।